ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूप कदा मह्यं ददाति स्वपदान्तिकम्। हे कृष्णा करुणा सिन्धु दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधा कान्त नमस्तुते। सप्तकाञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने। नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्तवृंद। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। एक मिनिट, हाँ एक कॉल अटेंड करी लूं। हरे कृष्णा। जल्दी करो ना।
अथ प्रथमोऽध्यायः। अर्जुन उवाच अर्जुन विषाद योगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामका पाण्डवाश्चैव किमकुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्य महतीं च मां व्यूढां द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरा महेश्वास भीमार्जुनः समायुधि युयुधानो विराटश्च द्रुपदश्च महारथा दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैवश्च नरपुङ्गव युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्वम् एव महारथान् अस्माकं तु विशिष्टाये तान्निबोधादिजोत्तम नायका मम सैन्यस्य सम्यक् तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जया अश्वत्थामा विकर्णश्च सोमदत्ता तथैव च अन्ये च बहवो शूरा मदर्थे त्यक्तजीविता नानाशस्त्रपरायणा सर्वे युद्धविशारदः अपर्याप्ततदस्माकं भस्माभिरक्षितम् पर्याप्तं त्वदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थितः भीष्ममेवाभिरक्षन्तु भवन्त सर्व एव हि तस्य सञ्जयनयन् हर्षं कुरु वृद्धपितामहः सिंहनादं विनद्योच्चे शङ्खदद्मौ प्रतपवान् ततः शङ्खश्च भैर्यश्च प्रणवान् गोमुखा सहसैवाभ्यहन्यन्त सशब्दस्तु मूलोऽभवत् ततः श्वेते ये युक्ते महति सन्दने स्थितो माधवा पाण्डवाश्चैव दिव्यशङ्खोत्प्रदत्मतो पञ्चजन्य ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रदद्मो महाशङ्ख भीमकर्मा वृकोदरः नन्दविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषः मणिपुष्पिकौ काश्यश्च परमेश्वरः शिखण्डी च महारथः दृष्टद्युम्ने विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खदद्मो पृथक् पृथक् सघोषोधार्तराष्ट्राणां हृदयानि ददारत नभश्च पृथिवीं चैव तुमुलोऽभ्यननुदायन अथ व्यवस्थितान् द्रष्टा धार्तराष्ट्रान् कपिध्वज प्रवृत्ते शास्त्रसम्पाते धनुरुद्यम पाण्डव ऋषिकेशं तदा वाक्यम् इदमहामहीपते अर्जुन उवाच सेनोरुभयोर्मध्ये कथं स्थाप्यते मे रक्षिता यावदेतानिरीक्षे अहं योद्धकामान् अवस्थितान् कर्मया सह योद्धव्यम् अस्मिरन् समुद्यमे योत्समानान् वेक्ष्येऽहं य एते अत्र समागतः धार्तराष्ट्रस्य दुर्बुद्धे प्रियचिकीर्षव संजय उवाच एवमुक्तो ऋषिकेश गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षितान् उवाच पार्थ पश्येतान् समावेतान् कुरुनीति तत्र पश्चात् स्थितान् पार्थ पितॄनथ पितामहान् आचार्यान् मातुलान् भ्राता पुत्रान् पौत्रान् सखींस्तथा श्वाशुरान् सुहृदंश्चैव सेनयोरुभयोरपि तान् समीक्ष्य च कौन्तेय सर्वान् बन्धूनवस्थितान्
कृपया परया विष्णु विषिदन्निदमं ब्रवीत् दृष्टे मम स्वजनं कृष्णं युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं त्रंसते हस्तात् तच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयान् पश्यामि हत्वा स्वजनमावहे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगसुखानि च त इमेव स्थिता युद्धे प्राणं त्यक्त्वा धनानि च आचार्य पितरः पुत्रस्तथैव च पितामहः मातुला श्वशुरा पौत्रा शाला सम्बन्धिनस्तथा तानहं हन्तुमिच्छामि दन्तोऽपि मधुसूदन अपि त्रैलोक्यराज्यं हेतो किं नु मही कृते निहत्य धार्तराष्ट्रान् का प्रीतिः स्यार्जनादन पापमेवाश्रयेदस्मान् हेत्वेन तान् आततायिन तस्मान्नर्हा वयं हर्तुं धार्तराष्ट्रान् समान्धवान् 5 मिनिट स्वजनं हि कथं हत्वा सुखिना श्याम माधव यद्यपेतेन पश्यन्ति लोभो वहत चेतसा कुलक्षय कृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापदस्मान्निवर्तितं कुलक्षय कृतं दोषं प्रपश्यद्भिः जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातन धर्मे नष्टे कुलकृष्णं धर्मो अभिभवत्युच अधर्माभिर्भवात् कृष्ण प्रद्युषन्ति कुलस्त्रिय स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णशङ्कर शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रिया दोषे रेते कुलज्ञानं वर्णशङ्करकारके उत्साद्यन्ते जातिधर्मा कुलधर्माश्च शाश्वतः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवत्येतत् एतो अहोबत महत्पापं कर्तुं व्यवसिता वयं यत्राज्य सुखलोभेन हन्तुं स्वजनमुद्यतः यदि मां अप्रतिकारं शस्त्रं शस्त्रपरायणः धार्तराष्ट्रारणे हन्तुं तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वा अर्जुनं साङ्ख्ये रथोपस्थ्य उपाविशत विसृज्य सशरं चापं शोकसंविघ्नमानसा ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोग नाम प्रथमोऽध्यायः हरे कृष्णा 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 हरे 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 राम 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 हरे हरे આપણે દ્વિતીય અધ્યાય સ્ટાર્ટ કરીએ એ પહેલા પેલા ભાઈને એકવાર બોલાવી લઈએ કદાચ ડિસ્પ્લે અહીંયા કરી આપે તો તમને બધાને વાંચવાનું પડે
अथ द्वितीयोऽध्यायः साङ्ख्ययोगः। सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदन। श्रीभगवान् उवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्गम् अकीर्तिं करमर्जुन क्लेब्यं मास्मगम पार्थ उपपद्यते शूद्रं दौर्बल्य शुद्धं हृदय दौर्बल्यं त्यक्तस्तिष्ठिः परन्तप। अर्जुन उवाच कथं भीष्ममहं साङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजाहार्वरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तु भिक्षमापीह लोके हत्वार्थं कमांस्तु गुरुनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः करिन्नो गरयो यद्वा जयेम यदि वा न जयेषु यानेव हत्वा न जिजीविषाम् ते अवस्थिता प्रमुखे धार्तराष्ट्रः कार्पण्यदोषोपहतः स्वभाव पृच्छाम्यतां धर्मसम्मूढचेता यच्छ्रेयस्यां निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं त्वादिमार्गां प्रपन्नं। थोड़ा मोटा राख चाल नहीं प्रपश्यामि ममाप्नुबनुद्या यच्छोकमच्छूषणमिन्द्रियाणाम् अवाप्य भूमा सपत्नवृद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेश प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वच। श्रीभगवान् उवाच अशाचन्वशोचस्व पग्नावादांश्च भाससे गतासु न गतासूश्च नानुशोचन्ति पण्डिता न त्वेवाहं जातु नाशं न त्वं नेमे जनाधिपा न चैव भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरं तथा देहान्तरप्राप्तिः धीरस्तत्र न मुह्यति मात्रस्पर्शस्तु कौन्तेय शीतोष्ण सुखदुःखदा आगमापायिनो नित्यस्तं ततिक्षस्व भारत यं हि न व्यथयन्ते पुरुषं पुरुषर्षभ समदुःख सुखं धीरं सोमृद्धतप्ताय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः। इट्स इकोइंग इको आ रहा है। आगमनापायिनो नित्यस्तं तितिक्षस्व भारत आना म्यूट करें તમારો અવાજ ત્યાં સ્ટીમ્યુલેટ છે એગ્રી एक मिनट ओके हाँ बराबर ना हजी पण बहु ज एक स्पीकर बंद करવું પડશે एक मिनिट वेट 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 स्पीकर बंद કરવું પડશે हरे कृष्ण ओके ना हजी पण आने दूर राखी दो आनी जरूर नहीं ना तो आ बंद कर दो आनी बंद कर आने आ काढ़ी ज नाख आखो काढ़ी वी कैन लीव दिस मीटिंग અને આ લીવ મીટિંગ કરી દે આમાં આની જરૂર નથી हरे कृष्ण ओके गुड ओके કારણ કે માઇક બંધ છે ને અહીંયાનો તો ત્યાંથી આવતો હશે એમ આઈ ઓડિબલ હરે કૃષ્ણ online Hare Krishna Zoom Yes. Am I audible on Zoom online Yes, you are. Hare Krishna બેટા બધી Hare જગ્યાએ Krishna Mataji. કદાચ મ્યુટ હશે yes yes we can okay Preeti okay good yes they can hear okay
યમ હિ ન જે બોલશે હમ. તો ત્યાં અવાજ આવશે ઓકે અને કદાચ તમારે એમને કેવું હોય કે ભાઈ you don't have to speak to તમારે કેવું પડશે કે તમારે મ્યુટ કરી દો. ઓકે રોહિન બધાને તો મ્યુટ જ રાખતું, પહેલેથી મ્યુટ કરી દો. જ્યારે કોઈને બોલવું હોય તો તમે વિડીયો કોલમાં જ કહી દો. યમ હિ ન વ્યથયન્તે પુરુષમ પુરુષર્ષભ સમદુઃખ સુખમ ધીરમ સોમૃતત્વાય કલ્પતે નાસતો વિદ્યતે ભાવો ના ભાવો વિદ્યતે સતઃ ઉભયોરપી દૃષ્ટાન્વો તવયોસ્તત્વદર્શિભિ. પ્રોજેક્ટર હા 17 નંબર શ્લોક, સેકન્ડ ચેપ્ટર, 17મો નંબરનો શ્લોક અને બીજો અધ્યાય. અવિનાશી તુ તદ્વિદ્ધિ યેન સર્વમિદં તતમ વિનાશમવ્યયસ્યાસ્ય ન કશ્ચિત કર્તુમર્હતિ અંતવંતૈ મે દેહા નિત્યસ્યોક્તા શરીરિણ અનાશીન પ્રમેયસ્ય તસ્માદ યુદ્ધસ્ય ભારત યેનં વેત્તિ હંતારમ યશ્ચૈनं મન્યતે હતમ ઉભો તૌ ન વિજાનીયો નાયમ હંતિ ન હન્યતે ન જાયતે મ્રિયતે વા કદાચિન નાયમ ભૂત્વા ભવિતા વા ન ભૂયઃ જો નિત્યમ શાશ્વતોऽયં પુરાણો ન હન્યતે હન્યમાને શરીરે વેદા વિનાશિના નિત્યમ એનમ અજમવ્યયમ કથમ સ પુરુષ પાર્થ કમ ઘાતયતિ હંકિકમ વાસાંસि જીર્ણાनि યથા વિહાય નવાનિ ગૃહણાનિ નરોપરાણિ તથા શરીરાણિ વિહાય જીર્ણાનિ અન્યાનિ સંયાતિ નવાનિ દેહ નૈनं છિન્નन्ति શસ્ત્રાણિ નૈनं દહતિ પાવકः ન ચૈनं ક્લેદયन्त्यापो ન શોષયતિ મારુતः અછેદ્યોऽયम् અક્લેદ્યોऽહम् અદાહ્યોऽહम् અશોષ્ય અહम् એવ ચ નિત્ય સર્વગત સ્નાણુ અચલોऽયં સનાતનઃ અવ્યક્તોऽયં અચિંત્યોऽયં અવિકાર્યોऽયં ઉચ્યતે તસ્માદેવં વિદિત્યૈनं નાનુશોચિતુમર્હસि અથ ચૈनं નિત્યજાतं નિત્યં વા મન્યસે મૃतं તથાપિ ત્વં મહાબાહો નૈनं શોચિતુમર્હસि જાતસ્ય હિ ધ્રુવો મૃત્યુ ધ્રુવો જન્મ મૃતસ્ય ચ તસ્માદપરિહાર્થે અર્થે ન ત્વં શોચિતુમર્હસि અવ્યક્તાદીની ભૂતાની વ્યક્તમધ્યાની ભારત અવ્યક્તનિધનાન્યેવ તત્ર કા પરિદેવના આશ્ચર્યવત પશ્યતિ કશ્ચિદેનમ આશ્ચર્યવત વદતિ તથૈવ ચાન્યઃ આશ્ચર્યવચ્ચૈનમન્ય શૃણોતિ શ્રુત્વાપેન વેદ ન ચૈવ કશ્ચિત દેહિ નિત્યમવધ્યોऽયં દેહે સર્વસ્ય ભારત તસ્માत् સર્વાણિ ભૂતાનિ ન ત્વં શોચિતુમર્હસि સધર્મમપી ચાવેક્ષ્ય ન કર્તુમ અપી કર્મર્હસि ધર્માદ્ધિ યુદ્ધ શ્રેયો યક્ષત્રિયસ્ય ન વિદ્યતે યદ્રચ્છાયા ચોપપન્નમ સ્વર્ગધારમપાવૃતમ સુખિન ક્ષત્રિયા પાર્થ લભન્તે યદ્રુમિદૃશમ અથ ચૈતત્વમિયં ધર્મ્યં સંગ્રામં ન કરિષ્યસि તત સ્વધર્મ કીર્તિ ચ हित्वा पापमवाप्स्यसि अकीर्ति चापि भूतानि कथयिष्यन्ति ते व्ययं सम्भवितस्य चाकीर्तिं मरणादितिरिच्यते भयाद्रणादृपरतं मन्यस्ते त्वां महारथा येषां च त्वां महाबाहो भूत्वा यास्यसि लाघवम् अवाच्य वादांश्च बहून् विदिन्तयश्चितवाहितः निन्दन्तस्त्व सामर्थ्यं ततो दुःखतरं नु किं हतो वा प्राप्स्यसि स्वर्गं जित्वा वा मोक्षसे महिं तस्मादुत्थिष्ठ कौन्तेय युद्धाय कृतनिश्चय समे दुःखे सुखे कृत्वा लाभालाभौ जया जयो ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्वमां शृणु बुद्धया युक्तो यया पार्थ कर्मबन्धप्रहास्यसि नेहाभिकमाराशोऽस्ति प्रत्यावायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यावसायित्मका बुद्धि एकेह कुरु नन्दन बहुशाखानन्त्यस्य बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चिता वेदवादर्था पार्थ नान्यदस्तीति वादन
કામાત્માન સ્વર્ગપરા જન્મ કર્મફલપ્રદા ક્રિયા વિશેષ બહુલાં ભોગેશ્વર્ય ગતિમ પ્રતિ ભોગેશ્વર્ય પ્રસક્તાનાં તયા અપહૃત ચેતસા વ્યવસાયિત્મિકા બુદ્ધિર સમાધૌ ન વિધીયતે ત્રૈગુણ્યા વિષયા વેદા નૈસ્ત્રૈગુણ્ય ભવાર્જુન નિર્દ્વંદ્વો નિત્ય સત્વસ્તો નિર્યોગક્ષેમ આત્મવાન યાવાન અર્થ ઉદપાને સર્વત સંપ્લુદોતકે તાવાન સર્વેષુ વેદેષુ બ્રાહ્મણસ્ય વિજાનત કર્મણેવાધિકારસ્તે મા ફલેષુ કદાચન મા તે કર્મફલ હેતુર મા તે સંગોસ્વકર્મણિ યોગસ્થ કુરુ કર્માણિ સંગમ ત્યક્તા ધનંજય સિદ્ધય સિદ્ધયો સમો ભૂત્વા સમત્વં સયોગ ઉચ્યતે દુરેણ હ્યવરમ કર્મ બુદ્ધિયોગ ધનંજય બુદ્ધો શરણમન્વિચ્છ કૃપણા ફલહેતવ બુદ્ધયુક્તો જહાતિહ ઉભે સુકૃત દુષ્કૃતે તસ્માદ યોગાય યુજ્યસ્વ યોગ કર્મસુ કૌશલમ કર્મજમ બુદ્ધિયુક્તા હિ ફલમ ત્યક્ત્વા મનીષિણાં જન્મ બંધર્વિમુક્તાઃ પદમ ગચ્છન્ટ નામયં યદા તે મોહકલિલં બુદ્ધિર્વ્યતતરિષ્યતિ તદા ગંતાસि નિર્વેદં શ્રોતવ્યસ્ય શ્રુતસ્ય ચ શ્રુતિ વિપ્રપ્રતિપન્ના તે યદા સ્થાયસ્ય નિશ્ચલા સમાધાવચલા બુદ્ધિસ્તદા યોગમવાપ્સ્યસि અર્જુન ઉવાચ સ્થિતપ્રજ્ઞસ્ય કા ભાષા સમાધિસ્થસ્ય કેશવ સ્થિતધિ કિમ પ્રભાષેત કિમાસીત વ્રજેત કિમ શ્રી ભગવાન ઉવાચ પ્રજહાતિ યદા કામાન સર્વાન પાર્થા મનોગણ આત્મનેવાત્મના તુષ્ટ સ્થિતપ્રજ્ઞસ્તદોચ્યતે દુઃખેન સ્વ અનુદ્વિગ્ધમના સુખેષુ વિગત સ્પૃહ વીતરાગ ભય ક્રોધ સ્થિરધીર્મુનિરુચ્યતે ય સર્વાત્ર નભિસ્નેહસ્તદ તત્પ્રાપ્ય શુભાશુભમ નાભિનંદન્તિ ન દ્વેષ્ટિ તસ્ય પ્રજ્ઞા પ્રતિષ્ઠિતા યદા સંહારતે ચાય કુર્મો અંગનિવાસય ઇન્દ્રિયાણીન્દ્રિયાસ્તેભ્યસ તસ્ય પ્રજ્ઞા પ્રતિષ્ઠિતા વિષયા વિનિવર્તન્તે નિરાહારસ્ય દેહિન રસોવર્જમ રસોપ્યસ્ય પરમ દ્રષ્ટા નિવર્તતે યતતો હેપી કૌંતેય પુરુષસ્ય વિપશ્યિતા ઇન્દ્રિયાણિ પ્રમાથીની હરંતી પ્રસભમ મન તાની સર્વાણી સંયમ્ય યુક્ત આસિત મત્પર વશે હે યસ્યેન્દ્રિયાણિ તસ્યા પ્રજ્ઞા પ્રતિષ્ઠિતા ધ્યાયતો વિષયાન પુંસ સંગસ્તેષુપજાયતે સંગાત સંજાયતે કામ કામાત ક્રોધોభిજાયતે ક્રોધાત ભવતિ सम्मोह सम्मोह સ્મૃતિવિભ્રમ સ્મૃતિભ્રંશાત બુદ્ધિનાશો બુદ્ધિનશ્ચાત પ્રનશ્યતિ રાગદ્વેષવિમુક્તેસ્તુ વિષયાનેન્દ્રિયેશ્ચરन् આત્મવૈશે વિધેયાત્મા પ્રસાદમધિગચ્છતિ પ્રસાદે સર્વદુઃખાનાં હાનિરસ્યોપજાયતે પ્રસન્નચેતસો હ્યાશુ બુદ્ધિઃ પર્યવતિષ્ઠતે નાસ્તિ બુદ્ધેય યુક્તસ્ય ન ચાયુક્ત ભાવના ન ચાભાવયત શાંતિર શાંતસ્ય કુતકુ સુખમ ઇન્દ્રિયાણામ હિ ચરતામ જન્મનો વિધીયતે તદસ્ય હરતિ પજ્ઞામ વાયુનાવ ઇમાંબસી તસ્માદ્યસ્ય મહાબાહો નિગૃહીતાની સર્વશ ઇન્દ્રિયાણિ ઇન્દ્રિયાર્થેભ્યસ્તસ્ય પ્રજ્ઞા પ્રતિષ્ઠિતા યા નિશા સર્વભૂતાનાં તસ્યાં જાગૃતિ સંયમી યસ્યાં જાગૃતિ ભૂતાની સા નિશા પશ્યતો મુને અપૂર્યમાણામ અચલમ પ્રતિષ્ઠમ સમુદ્રમાપ પ્રવિશન્તિ યદ્વત તત્કામાયમ પ્રવિશ્યતિ સર્વે સ શાંતિમાપ્નોતિ ન કામકામી વિહાય કામાન્ય સર્વાન પુમાશ્ચરતિ નિસ્પૃહ નિર્મમો નિરંકાર સ શાંતિમધિગચ્છતિ એષા બ્રહ્મ સ્થિતઃ પાર્થ નૈનાં પ્રાપ્ય વિમુહ્યતિ સ્થિતત્વાસ્યામ અંતકાલે બ્રહ્મ નિર્વાણમુચ્યતિ ઓમ તત્સદિતિ શ્રીમદ્ભગવદ્ગીતાસુ ઉપનિષત્સુ બ્રહ્મવિદ્યાયાં યોગશાસ્ત્રે શ્રીકૃષ્ણ અર્જુન સંવાદે સાંખ્યયોગ નામ દ્વિતીય અધ્યાયઃ હરે કૃષ્ણ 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 હરે હરે
हरे राम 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 हरे हरे। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच जायसी चेत् कर्मणस्ते मत्ता बुद्धिर् ત્રીજો અધ્યાય ચાલે છે। જાયસી ચેત કર્મણસ્તે મત્તા બુદ્ધિર્જનાર્દન તત્કિમ કર્મણિ ઘોરે માં નિયોજયસી કેશવ વ્યામિશ્રેણેવ વાક્યેન બુદ્ધિં મોહયસીવ મે તદેકં વદ નિશ્ચિત્ય येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणां न आरम्भां नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समधिगच्छति न हि कच्चित् क्षणमपि जातु तिष्ठ्यते कर्मकृत् कार्यते हवशः कर्म सर्वप्रकृतिजयगुणे कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस उच्यते। यस्त्वेन्द्रियाणि मनसा नियम्यारभते अर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। नियतं कुरु कर्मत्वं कर्म ज्यायो ह्यकर्मण यज्ञ शरीरयात्रापि च ते न प्रसीदेत कर्मण यज्ञार्थात् कर्मणो अन्यत्र लोकोऽयं कर्मबन्धन तदर्थं कर्म कौन्तेय मुक्तसंगः समाचर। स यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापति अनेन प्रशविष्यध्वम् एषो वष्टिश्च कामधुक् देवान् भावयतानेन ते देवान् भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविता तद्देर्दत्तान् प्रदायेभ्यो ये भुक्तेस्तेन एव स यज्ञाशिष्टाशिना सन्तो मुच्यन्ते सर्वकिल्बिषे भुञ्जते ते अघं पापं ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भव यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवं कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति यया अघायुरिन्द्रियारामो मोघं पार्थ स जीवति यस्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानव आत्मनेव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रय तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मेण वै हि संसिद्धिम् आस्थिता जनकादय लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद यद् आचरति श्रेष्ठो तत्तद् एवेतरो जनः स यत् प्रमाणं कुरुते लोकस्तद् अनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि ह्ययं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सीदेयुरेमे लोकान् न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि मा प्रजा सक्ताः कर्मण्य विद्वांसो तथा यथा कुर्वन्ति भारत कुर्यान्धिन्दास्तथा शक्तश्चिकीर्षु लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्ता समाचरन् प्रकृते क्रियमाणानि गुणे कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहम् इति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयो गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्दं विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युद्धस्य विगतज्वर ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये ते तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसा सदृशं चेष्टते शस्य प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्यार्थे रागद्वेषो व्यवस्थितो तयोर्न वशमागच्छेत् तो ह्यस्य परिपन्थिनो
श्रेयान् स्वधर्मो विगुण परधर्मे स्वनुस्थितात् स्वधर्मे निधनं श्रेय परधर्मो भयावह। अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः। श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भव महाशनो महापाप्मा विद्धेनं विहं वैरिणं द्रुमेणाविहते वह्नि यथा दर्शो मलेन च यथोल्बेनावृतो गर्भास् तथा तेनेमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेण नलेन च इन्द्रियाणि मनोबुद्धिर् अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनां तस्मात् त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहीयेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुर् इन्द्रियेभ्यो परं मनः मनसस्तु परा बुद्धिर् यो बुद्धे परतस्तु स एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानम् आत्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम्। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे कर्मयोग नाम तृतीयोऽध्यायः। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान् मनवे प्राह मनुरीक्ष्वाकवे ब्रवीत् एवं परम्परा प्राप्तिम् इमं राजर्षयो विदुः सकालनेह महता योगो नष्टः परन्तप स एवायं मया तेद्य योगः प्रोक्तः पुरातन भक्तोऽसि मे सखा चेति रहस्यमेतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीय त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सम्मन्यव्यात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोध मन्मया मामुपाश्रितः बहुवो ज्ञानतपसा पूता मद्भावमागता ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्तः हि देवता क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्ट गुणकर्मविभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययं न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञाता कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मेव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्मेति कवयप्रत्र मोहिता तत्त्वे कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणोऽपि बोद्धव्यं च विकर्मणः अकर्मणस्य बोद्धव्यं गहनो कर्मणा गतिः कर्मण्यकर्मणस्य पश्येत् कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् स यस्य सर्वे समारम्भा कामसङ्कल्पवर्जिता ज्ञानादिदग्धकर्माणि तमाहुः पण्डितं बुधा त्यक्त्वा कर्मफलं सङ्गं नित्यतृप्तो निराश्रयः कर्माभिप्रवृत्तोऽपि नैव किञ्चित् करोति यः निराशीर्यत चित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्मिषं यदृच्छालाभसन्तुष्टो दन्दातीतो निविमत्सरः समः सिद्धावसिद्धौ च कृत्वेऽपि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसं
यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नो ब्रह्मणाहुता ब्रह्मेव तेन गन्तव्या ब्रह्म कर्म समाधिना देवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्मज्ञा वापरे यज्ञं यज्ञेनैव पचूयति श्रोतादीन्द्रियाणि अन्ये संज्ञयाग्निषु जुह्वति शब्दादीन् विषयान्यन्य इंद्रियाग्निषु जुह्वति सर्वाणि इंद्रिया कर्माणि प्राणकर्माणि चापणे आत्मसंयोगे यज्ञाग्नो जुह्वति ज्ञानदीपिते द्रव्य यज्ञ तपो यज्ञ योग यज्ञस्तथा परे स्वाध्याय यज्ञ यज्ञश्च यतः संस्थिता व्रता अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषा यज्ञसृष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकस्य यज्ञस्य कुतोऽन्य कुरुसत्तम एवं बहुविधा यज्ञ वितता ब्रह्मणो मुखे कर्मञ्जा विद्धितान् सर्वान् ज्ञात्वा विमोक्षसे एवं ज्ञात्वा विमोक्षसे श्रेयान् धर्ममया यज्ञ ज्ञानयज्ञस्तपरन्तप सर्वकर्मखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि परिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानिनस्तत्त्वदर्शिनं यत्नात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान् शेषेण द्रव्यमन्यथो यस्यात्मनो नन्यथो मदि अपि चेतसि पापेभ्य सर्वेभ्य प्रापकृत्तम सर्वं ज्ञानप्लवेनैवं वृजिनः सन्तरिष्यसि यथेदांसि समद्रुग्ने भस्मात् सा कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धिं कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं च तत्परं संयतेन्द्रिय ज्ञानं लब्धा परं शान्तिम् अचिरेणाधिगच्छति अग्नश्च श्रद्धानश्च संशयात्मा विनिश्यति नायं लोकस्ति न परो न सुखं संशयात्मना योगं संन्यस्तकर्मणां नानसञ्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानमसम्भूतं यत्स्नं ज्ञानासीनात्मना चित्वेनं संशयं योगम् उत्तिष्ठोत्तिष्ठ भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे ज्ञानकर्म संयोगो नाम चतुर्थो अध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। अथ पंचमो अध्यायः कर्म संन्यास योगः। अर्जुन उवाच संन्यासं कर्मणां कृष्णं पुनर्योगं च संशसि यश्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्रीभगवान् उवाच संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। नेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगो पृथक् बाला प्रवदन्ति न पंडितः एकमप्यस्थितः सम्यक् उभयोर्विन्दते फलं यत्साङ्ख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं सांख्यं च योगं च य पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रिय सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्ते इति धारयन् ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा।
कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते न दत्ते कस्यचित् पापं न चैव सकृतं विभु अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषानाश्रितमात्मनः तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानस्तन्निष्ठा तत्परायण गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषा विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पण्डितः समदर्शिनः इहैव तर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिता न प्रहृष्टेत् प्रियप्राप्यं न द्विजेत् प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शे स्वसक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखम अक्षयम अश्नुते ये हि संस्पर्शजा भोगा दुःखयोनय एव ते आद्यन्तवन्तय कौन्तेय न तेषु रमते बुधा शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नर योऽन्तसुखान्तररामस्तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतादिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषा छिन्नद्वेधा यतात्मान सर्वभूतहिते रता कामक्रोधो विमुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यांस् स्पर्शान् कृत्वा बहिर्बाह्यांस् चक्षुश्चैवान्तरे भ्रुवो प्राणापानो समो कृत्वा नासाभ्यन्तरचारिणो यतेन्द्रियमनो बुद्धिर्मुनिर्मोक्षपरायण विगतेच्छाभयक्रोधो य सदा मुक्त एव स भोक्तारं यज्ञतपसां सर्वलोकान् महेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिरुच्यते ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे कर्मसन्न्यासयोग नाम पंचमोऽध्यायः हरे कृष्णा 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 हरे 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 राम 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 हरे हरे अथ षष्ठोऽध्यायः आत्मसंयमयोगः श्रीभगवान् उवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निराग्निर्न चाक्रिया यं सन्न्यासमिति प्राहुर्तं विद्धि योगं तं विद्धि पाण्डव न ह्यस्यन्यस्य संकल्पो योगी भवति कश्चन आरुरुक्षो मुनिर्योगं कर्मण कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हीनेन्द्रियार्थेषु न सर्वकर्मस्वनुसज्जते सर्वसंकल्पसन्न्यासी योगारूढस्तदुच्यते उद्धेरात्मनात्मानम् आत्मानं नवसादये आत्मेव ह्यात्मनो बन्धुर् आत्मेव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मानात्मनात् जितः आत्मना अनात्मनस्तु शत्रुत्वे वर्तते आत्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानपमानयो ज्ञानविज्ञानदृप्तात्मा कुटस्थो विजितेन्द्रिय युक्त इत्युच्यते योगी समलोष्टास्मकाञ्चन सुहृन्मित्रारुदासीन मध्यस्थद्वेषबन्धुषु साधुर्ध्वपीदपापेषु समबुद्धिर्विशिष्यते योगी युञ्जित सततम् आत्मानं रहसि स्थित एकाकी यत चित्तात्मा निराशीरपरिग्रह शुचो देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्यतं नातिनीचं चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यत चित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मा विशुध्यते
समं कायशिरो ग्रीवं धारयन्नचलं स्थिरं सम्प्रेक्ष्य नासिकाग्रं स्वं दिशयांश्चावलोकयन् प्रशान्तात्मा विगतभिर्ब्रह्मचारी व्रते स्थितः मनसंयम्य मच्चित्तो युक्त आसीत मत्पर युञ्जेनैव सदात्मानं योगी नियतमानसा शान्तिनिर्वाणपरमा मत्संस्थामधिगच्छति नात्यस्ततस्तु योगोऽस्ति न चैकाग्रमनस्ततः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्तहारस्विहारस्य युक्तचर्म युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तं मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिना यतचित्तस्य युञ्जतो योगमात्मना यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्टति सुखमात्यत्मिकं यत्तद् बुद्धिर्ग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यतेनाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्याद् दुःखसंयोगम् अवियोगं योगसंज्ञितम् य निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा संकल्पः प्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनयम्य समन्तत शनैरुपरमेत् बुद्धया धृतिगृहीतया आत्मसंस्थमनं कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चलति मनश्चञ्चलमस्थिरं ततस्ततो नियम्येताद् मन्येव वयं वशं नयेत् प्रशान्तमनसं येन योगिनं सुखमुत्तमम् उपेति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जनेव सदात्मानं योगी विगतकल्मष सुखेन ब्रह्मसंस्पर्श अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शन यो मां पश्यति सर्वत्र मयि पश्यति सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजन्त्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते अर्जुन उवाच आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलास्त्वं स्थितिं स्थिरां चञ्चलं हि मनः कृष्णं प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करं श्रीभगवान् उवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्तो माप्तुमुपायत अर्जुन उवाच अयतिः श्रद्धयोपेतो योगाच्चलितमानसा अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति कच्चिनो भयविभ्रश्च छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण छेतुमर्हसि यशेषतः तदन्यः संशयस्यास्य छेता न ह्युपपद्यते श्रीभगवान् उवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकुत्कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतान् लोकान् उषित्वा शाश्वती समा शुचिनां श्रीमता गेहे योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भविति धीमता एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूय संसिद्धौ कुरु नन्दनं पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि स जिज्ञासुरपि योगस्य
शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिष अनेक जन्मा संसिद्ध ततो यान्ति परां गतिं तपस्वी अभ्यधिको योगी ज्ञानीभ्योऽधिमतोऽधिकः कर्मीश्चाभीधिको योगी तस्माद् योगी भवार्जुन योगिनापि सर्वेषां मद्गतेरन्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमामतः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे आत्मसंयोग योग नाम षष्ठोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। स्विच ऑफ कर दो, बंद कर दो। अथ सप्तमो अध्यायः ज्ञान विज्ञान योगः। मया सक्ता मनः पार्थ योगं युञ्जन्मदाश्रया असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेहं सविज्ञानम् इदं वक्ष्यामि शेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यम् अवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्न प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूता महाबाहो येदं धार्यते जगत् एतद्योनिनि भूतानि सर्वाणीति बधारयत्। अहं कृष्णस्य जगत प्रभव प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहम् अप्सु कौन्तेय प्रभास्मि शशिसूर्यय प्रणव सर्ववेदेषु शब्दखे पौरुषं नृषु पुण्यो गन्धा पृथिव्यां च तेजश्चास्मि विभावसो। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्मविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्तेवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिः गुणमये भावि एभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्य परमव्ययम्। देवी हेषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतान्तरन्ति ते। न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमा मायापहृत ज्ञानम् आसुरीं भावमाश्रितं। चतुर्विधा भजन्ते मां जना सुकृतिनो अर्जुन आर्तो जिज्ञासु अर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रिय उदारः सर्व एवेते ज्ञानी त्वात्मैव मे मतम् आस्थितः स युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेव सर्वमिति स महात्मा सुदुर्लभः। कामे स्थिरितज्ञान प्रपद्यन्ते अन्यदेवता तं तं नियमम् आस्थाय प्रकृत्या न्यदा स्वयं। यो यो यां यां तनुं भक्तां श्रद्धया रचितुमिच्छति तस्य तस्य चलां श्रद्धां तामेव विदधाम्यहम्। ये त्वया श्रद्धया युक्तस्तस्याराधनामीहते लभते च ततः कामान् मय्येव विहितान् हिताम्। अन्तुवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्त्या यान्ति मामकम्। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयो परं भावमजानन्तो मामव्ययम् अनुत्तमम्। नाहं प्रकाश सर्वस्य योगमाया समावृत मूढोऽहं नाभिजानाति लोको मामजमव्ययम्। वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां तु अन्तगतः पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्तं
भजन्ते मां दृढव्रता जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदु कृत्स्नम् अध्यात्मकर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदु प्रयाणकाले अपि च मां ते विदुर्युक्तचेतसाम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। हरे कृष्णा हरे